वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निकमहाभाष्ये अष्टमाह्निके स्थानिवदादेशो नल्विधौ इति सूत्रम् आरंभनीयं वा न वा इत्यंशः, तथा अनल्विधौ इति कर्तव्यं वा न वा इत्यंशश्च अंशद्वयं प्रस्तूयते। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति स्थानिवदादेशो नल्विधौ इति सूत्रं कर्तव्यं वा न वा, स्थान्यादेशयोः स्वरूपभेदः वर्तते, अतः स्थानिकार्यम् आदेशेन सिद्ध्यते, तदर्थं सूत्रम् आरम्भणीयम् इति प्रथमः अंशः। द्वितीयः अंशः सूत्रारंभस्य यत् प्रयोजनं वर्तते तत् प्रयोजनं नाम यदि सूत्रं न स्यात् तर्हि आङ्गोयमयनः इत्यादौ हनधातोः यत् कार्यमुक्तं तत् कार्यं वधादेशस्य न स्यात्। एतादृशकार्यसम्पादनाय अतिदेशसूत्रम् आवश्यकम् इत्युक्तम्। लोकन्यायतः अयम् अतिदेशः न सिद्ध्यति, अतः अवश्यं सूत्रम् आरम्भणीयम् इति सूत्रारम्भस्य प्रयोजनमुक्तम्। परन्तु ज्ञापकेनैव अतिदेशः सिद्ध्यति, तस्मात् अनेन योगेन प्रयोजनं नास्ति इति सूत्रं प्रत्याख्यातम्। तृतीयः अंशः यदि अतिदेशः ज्ञापकसिद्धः भवति तर्हि स्थानिवत् आदेशः अयम् अंशः सिद्ध्यति। परन्तु अनल्विधौ इति निषेधांशः कथं सिद्ध्यति इति प्रश्नः। तस्य समाधानं पाठ्यांशे उच्यते। चतुर्थः अंशः सूत्रारम्भेपि अनल्विधौ सूत्रप्रत्याख्यानं पूर्वं कृतम्। इदानीं सूत्रारम्भपक्षः। सूत्रारम्भेपि अनल्विधौ इति विधिपदघटितं किमर्थं? केवलम् अनल् इत्येव भवतु इति आक्षेपः। पंचमः अंशः विधिग्रहणं किमर्थं? सामान्यातिदेशे विशेषस्य अतिदेशः न भवति, तदर्थं कश्चन प्रयत्नः कार्यः। स च प्रयत्नः विधिग्रहणात्मकः। एवञ्च विधिग्रहणस्य प्रयोजनं वर्तते अयं पंचमः अंशः। षष्ठः अंशः तत्र विधिग्रहणं मास्तु, यदि विधिग्रहणं न स्यात् तर्हि सर्वविभक्त्यन्तः समासः न सिद्ध्यति, तदर्थं विधिग्रहणमिति पूर्वस्मिन् पाठ्यांशे निरूपितम्। तत्र विचारः तस्मिन् सन्दर्भे विचारः क्रियते स्थान्यलाश्रये विधौ प्रतिषेधः अथवा अविशेषेण, नाम आदेशे आदेशिनि च विधौ कर्तव्ये प्रतिषेधः उत स्थान्यलाश्रये विधौ कर्तव्ये प्रतिषेधः इति विचारः षष्ठः अंशः।
ఏతే అస్య పాఠ్యాంశస్య ముఖ్యాః అంశాః. ఉపోద్ఘాతః స్థానివదాదేశో నల్విధౌ. పూర్వముక్తం స్థాన్యాదేశయోః స్వరూపభేదः వర్తతే. అతః స్థానిని యత్ కార్యం తత్ కార్యం ఆదేశే నైవ సిద్ధ్యతే తదర్థం సూత్రం ఆవశ్యకమితి. తత్ర కిముక్తం లోకన్యాయతః సిద్ధ్యతి కిల. కథం తస్థానాపన్నః తద్ధర్మం లభతే. గురోః స్థానే శిష్యః యాజ్యకులాని గత్వా అగ్రాసనాదీని లభతే కిల. అతః లోకన్యాయేనైవ సిద్ధ్యతే. అతః సూత్రం అనావశ్యకం ఇతి. తతః కిముక్తం లోకన్యాయస్యాపి బాధకః పురుషారంభः భవతి. అత్ర పురుష ప్రయత్నः కः వర్తతే? స్వం రూపం శబ్దస్య శబ్ద సంజ్ఞా ఇతి. అతః అవశ్యం అతిదేశ సూత్రం వక్తవ్యం ఇత్యుక్తం. తదనంతరం సూత్రం ప్రత్యాఖ్యాతం. జ్ఞాపక సిద్ధత్వేన ఇదం సూత్రం అనావశ్యకం ఇతి. యుష్మదస్మదోరనాదేశే ఇతి సూత్రస్థం అనాదేశగ్రహణం అతిదేశస్య జ్ఞాపకం ఇతి. ఏతత్ సర్వం పాఠ్యాంశే వివ్రియతే. తతః కిముక్తం అయం యోగః అస్తి భవతో నామ సూత్రారంభ సమయే అయం విచారः ప్రస్తూయతే. ఆరభ్యమానేపి అస్మిన్ యోగే విధిపదఘటితం అనల్విధౌ ఇతి కర్తవ్యం వా నవ. నామ విధిగ్రహణం మాస్తు. అనల్ స్థానివదాదేశోనల్ తావన్మాత్రమేవ భవతు. విధిగ్రహణం కిమర్థం ఇతి. తస్య సమాధానం కిముక్తం? ప్రాధాన్యేన అప్రాధాన్యేన వా అలాశ్రయణే తదేకం. తతః కిముక్తం? సామాన్యాతిదేశే విశేషస్య అతిదేశः న భవతి ఇత్యుక్తం. విధిగ్రహణ సామర్థ్యాత్ యథా సామాన్యస్య అతిదేశः ఏవమేవ విశేషస్యాపి అతిదేశో భవతి ఇతి. ఉదాహరణార్థం క్త్వా ప్రత్యయः. క్త్వా ఇత్యత్ర సామాన్యధర్మాः క్త్వాత్వం ఏవం ప్రత్యయత్వం ఏతాదృశాः సామాన్యధర్మాः నామ వ్యాపకధర్మాः. ప్రత్యయత్వం భవతు వ్యాపకధర్మः. వ్యాప్యధర్మः విశేషధర్మः భవతి. కः వ్యాప్యధర్మः భవతి? వలాదిత్వం వల్త్వం అయం విశేషధర్మः. ఏవంచ విధిగ్రహణ సామర్థ్యాత్ విశేషాతిదేశోపి భవతి ఇతి పాఠ్యాంశే ప్రస్తూయతే. స్థానివదాదేశో నల్విధౌ. స్థానివత్ ఆదేశः అనల్విధౌ. ఇదం సూత్రం అతిదేశ సూత్రం. కిమర్థం ఇదం అతిదేశ సూత్రం ఉచ్యతే ఇత్యుక్తౌ యది స్వరూపభేదः వర్తతే తత్ర పూర్వస్య ఏ ధర్మాः వర్తంతే తే ధర్మాः తద్భిన్నే నైవ అనువర్తంతే. కుతః? స్వరూపభేదాత్. ప్రకృతే స్థానే ఆదేశः. అనయోః స్వరూపభేదः వర్తతే. అన్యః స్థానే భవతి, అన్యః ఆదేశः భవతి. అతః స్థానికార్యం ఆదేశే న ప్రవర్తేత. తర్హి కో వా దోషः? ఏకం దోషం ప్రదర్శయామి. ఆంగోయమహనః. అనేన సూత్రేణ
किमुच्यते आत्मनेपदम् उच्यते आहते आघ्नाते आघ्नते आत्मनेपदम् लुङि हनधातोः वधादेशः उच्यते इदानीं स्थानी अन्यः भवति आदेशः अन्यः भवति हनधातोः आत्मनेपदम् उक्तं तर्हि आहते इत्यत्रैव आत्मनेपदं भवति आवधिशिष्ट तत्र वधादेशस्य आत्मनेपदं न सिद्ध्येत् अतः स्थानिवदादेशो नल्विधौ इति अतिदेशसूत्रम् आवश्यकम् इत्युक्तं ततः कश्चन वदति नैतदस्ति प्रयोजनं लोकतः एतत् प्रयोजनं भवितुं नार्हति लोकन्यायेनैव अयम् अतिदेशः सिद्ध्यति किल कथं तस्थानापन्नः तद्धर्मं लभते गुरोः स्थाने गुरुपुत्रः अथवा शिष्यः याज्यकुलानि गच्छति तत्र गुरोः यादृशं संभावनादिकं यादृशं पूजादिकं भवति तत्सर्वं शिष्यस्यापि भवति अतः लोकन्यायेनैव अतिदेशस्य सिद्धत्वात् अतिदेशसूत्रं मास्तु नैतदस्ति प्रयोजनं कुतः लोकतः अतः लोकन्यायेनैव सिद्धत्वात् अतिदेशसूत्रस्य आवश्यकता नास्ति इति आक्षेपः कृतः आक्षेपकेन किमुक्तं पूर्वं स्थानिवदादेशो नल्विधौ इति लोकन्यायेनैव सिद्ध्यते अतः स्थानिवत् सूत्रं मास्तु इति किल उक्तं तदनन्तरम् इदानीं प्रयोजनवादी सूत्रारम्भवादी वदति सूत्रारम्भं समर्थयते कथं दृष्टान्तस्यापि पुरुषारम्भः निवर्तकः भवति लोकन्यायस्य पुरुषारम्भः निवर्तकः भवति लोकन्यायः तस्थानापन्नः तद्धर्मं लभते इति लोकन्यायः अस्य लोकन्यायस्य पुरुषारम्भः निवर्तकः पुरुष प्रयत्नः कः स्वं रूपं शब्दस्य शब्दसंज्ञा इति पुरुष प्रयत्नः वर्तते पाणिनीयं सूत्रं वर्तते स्थानि स्वरूपस्यैव ग्रहणम् इति स्वं रूपं स्वरूपस्यैव ग्रहणम् इति प्रकृते स्थानिनः स्वरूपम् अन्यत् आदेशस्य स्वरूपम् अन्यत् अतः लोकन्यायेन अतिदेशः नैव सिद्ध्यति तदर्थम् अतिदेशसूत्रम् आवश्यकम् इति प्रयोजनवादिना उक्तं तदानीं ज्ञापकेन अतिदेशः सम्पादयितुं शक्यते अतः सूत्रं मास्तु इति प्रत्याख्यानवादी कथयति आचार्य प्रवृत्तिर्ज्ञापयति स्थानिवदादेशो भवति इति आचार्य प्रवृत्तिः ज्ञापयति कथम् आचार्यस्य आचार्याणां व्यवहारः किं सूत्रं ज्ञापकं भवति इत्युक्तौ युष्मदस्मदोरनादेशे इति सूत्रम् युष्मदस्मदोः अनादेशे अस्य सूत्रस्य कः अर्थः युष्मदस्मदोः अनादेशे आदेशभिन्ने हलादौ विभक्तौ परतः किं भवति आत्वं भवति
युवाभ्याम आवाभ्याम युष्मत् शब्दः भ्याम प्रत्ययः युवादेशः अथवा आवादेशः युवावौ द्विवचने तदनन्तरं युष्मदस्मदोः अनादेशे आदेशभिन्नः हलादिः विभक्तिः परत्वेन वर्तते अनेन सूत्रेण आत्वं कृतं युव आभ्याम सवर्णदीर्घे युवाभ्याम आवाभ्याम अत्र विभक्तेः विशेषणं वर्तते अनादेशे इति आदेशभिन्ने विभक्तौ परतः किमर्थम् इदं विशेषणम् उपात्तम् इत्युक्तौ युष्मभ्यम् इति उदाहरणं स्वीकुर्मः युष्मत् शब्दात् भ्यस् प्रत्ययः भ्यसोभ्यं भ्यम आदेशः युष्मद् युष्मभ्यं तत्र भ्यम इति वर्तते इदानीम् अनादेशे इति किमर्थम् उच्यते हलादौ विभक्तौ परतः आत्वं विधीयते परन्तु यदि आदेश सहितः भवति नाम आदेशः यदि विभक्तेः आदेशः प्रवर्तते तर्हि तादृशस्थले आत्ववारणाय अनादेशे इति विशेषणमुक्तम् भवता किमुक्तं स्थानिवत् सूत्रं नास्ति इति मास्तु स्थानिवत् सूत्रम् इदानीं युष्म युष्मभ्यं भ्यम इति विभक्तिः भवति वा स्वौजसमौ तत्र भ्यम इति नास्ति ताभ्यां भ्यस् नाम प्रत्ययत्वं विभक्तित्वं कस्य वर्तते भ्यस् इत्यस्य वर्तते भ्यम इत्यस्य प्रत्ययत्वं विभक्तित्वं नास्ति तर्हि आत्वस्य प्रवृत्तिरेव नास्ति तर्हि तद्वारणाय कृतं यत् अनादेशग्रहणं वर्तते तत् व्यर्थं सत् किं ज्ञापयति आदेशः स्थानिवत् स्यात् इति इदानीं युष्मभ्यम् इत्यत्र स्थानिवद्भावः प्रवर्तते तद्व्यावृत्त्यर्थं नाम यदि स्थानिवद्भावः आत्वं स्यात् तद्वारणाय अनादेशे इत्युक्तं नाम अनादेशे इति ज्ञापनोत्तरं स्वांशे चरितार्थम् एतावता किं लब्धम् आदेशः स्थानिवत् स्यात् इति भवतु आदेशः स्थानिवत् भवति परन्तु अनल्विधौ इति कथं लभ्यते इति प्रश्नः कुतः आदेशः स्थानिवत् भवति तर्हि अनल्विधौ इति निषेधः अनेन न लभ्यते अल्विधावपि स्थानिवद्भावः स्यात् इत्युक्तौ अदो जग्धिर्ल्यप्तिकिति ज्ञापनेन अयमपि अंशः साध्यते अतः जग्धि आदेशः विधीयते जग्धि इत्युक्तौ इकारः उच्चारणार्थः जग्ध कदा कस्मिन् परे ल्यप् तिकिति ल्यपि परे एवमेव तिकिति तादौ किति परे जग्धः अदधातोः तप्रत्यये जग्धः प्रकृते आदेशः स्थानिवत् भवति एतावन्मात्रमस्ति अदो जग्धिः ल्यप् तिकिति ल्यबादेशः तस्य स्थाने क्रियते क्त्वा प्रत्ययस्य स्थाने क्रियते समासे अनैपूर्वोक्त्वो ल्यप् क्त्वः ल्यबादेशः विधीयते
इदानीं स्थाने क्त्वा प्रत्ययः आदेशः ल्यप् आदेशः स्थानिवत् स्यात् तर्हि यदि आदेशस्य स्थानिवद्भावः तदानीं तादिकित्वं ल्यपि सिद्ध्यत्येव तिकिति इत्यनेनैव जग्ध्यादेशसिद्धौ तत्सम्पादनाय नाम ल्यपि परे आदेशसम्पादनाय कृतं यत् ल्यग्रहणं वर्तते तत् व्यर्थं सत् किं ज्ञापयति अल्विधौ स्थानिवद्भावः न भवति इति ज्ञापयति। इदानीम् उच्यते नाम प्रत्याख्यानवादिना किमुक्तम् आदेशः स्थानिवद् भवति अयमंशः ज्ञापकसिद्धः इति। ज्ञापकसिद्धः केन युष्मदस्मदोरणादेशे अतः सूत्रं नास्ति अदो जग्धिर्ल्यप्ति किति तेन साध्यते इत्यपि उक्तं परन्तु तस्य आशयम् अजानन् कश्चन शङ्कां करोति। इदानीं भवता किमुक्तं युष्मदस्मदोरणादेशे इति किल तेन ज्ञापनेन आदेशः स्थानिवद् भवति इत्युक्तं। यदि अल्विधावपि अयं स्थानिवद्भावः स्यात् तर्हि दोषः आगच्छति। कुत्र? द्यौः एकम् उदाहरणं पश्यामः। दिव शब्दात् सुप्रत्ययः प्रथमा विभक्तौ एकवचने दिव औत् वकारस्य औकारादेशः यनादेशे ऋत्वे विसर्गे द्यौः इति रूपं। भवता किमुक्तं ज्ञापनेन अतिदेशः सिद्ध्यति इत्युक्तं। यदि ज्ञापनेन अतिदेशः सिद्ध्यति तर्हि दिव वकारस्य स्थाने औकारः कृतः आदेशः स्थानिवद् भवति। तर्हि हल्त्वम् अतिदिश्यते। तर्हि हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल तेन सूत्रेण सुलोपः प्राप्नोति। अयं दोषः। एतादृशाः बहवः दोषाः वर्तन्ते। यदि केवलम् अतिदेशः ज्ञापनेन साध्यते अनल्विधौ इति यदि न स्यात् इति आरम्भवादिना शङ्का कृता तदानीं प्रत्याख्यानवादी वदति पूर्वमुपपादितम् अदो जग्धिः ल्यप् तिकिति तादौ किति परे ल्यपि परे किं विधीयते जग्ध्यादेशः विधीयते। तत्र ल्यग्रहणं व्यर्थं सत् किं ज्ञापयति अल्विधौ अयं न प्रवर्तते इति ज्ञापयति। एवञ्च द्यौः दिव औत् वकारस्य औकारः कृतः परन्तु हल्न्याभ्यो दीर्घात् अलाश्रयः विधिः। अलाश्रये विधौ कर्तव्ये स्थानिवद्भावः न भवति। अयमपि ज्ञापकेन साध्यते। एवञ्च आदेशः स्थानिवत् स्यात् इति ज्ञापकसिद्धः अल्विधौ न प्रवर्तते। अयमपि ज्ञापकसिद्धः। तस्मात् नार्थः योगेन नाम अनेन सूत्रेण प्रयोजनं नास्ति। अतिदेशसूत्रं मास्तु
इति प्रत्याख्यानवादिनः आशयः। सूत्रं प्रत्याख्यातम् अयमेकः पक्षः भवतु। सूत्रम् अस्तु। सूत्रारम्भपक्षेपि अनल्विधौ इति विधिपदघटितम् अनल्विधिग्रहणं मास्तु इति आक्षेपः क्रियते। विधिग्रहणस्य पूर्वं प्रयोजनं किमुक्तं? यदि विधिग्रहणं न स्यात् तर्हि स्थानिवदादेशो नल् इति तावन्मात्रं स्यात् तर्हि सर्वविभक्त्यन्तः समासः नैव सिद्ध्येत्। अला विधिः अल् विधिः, अलः परस्य विधिः अल् विधिः, अलः स्थाने विधिः अल् विधिः, अलि विधिः अल् विधिः, एतादृश बहुविध विभक्त्यन्त समास संपादनाय विधिग्रहणं कृतम् इत्युक्तम्। नाम विधिग्रहणेन सर्वविभक्त्यन्तः समासः, भाष्ये किमुक्तं? सर्वविभक्त्यन्तः समासः यथा विज्ञायेत इति। तदेकं प्रयोजनम्। अथवा विधिग्रहणेन प्राधान्येन अप्राधान्येन वा अलाश्रयणे इति। इदानीम् उच्यते विधिग्रहणं मास्तु, स्थानिवदादेशो अनल् तावन्मात्रं भवतु। यदि विधिग्रहणं न स्यात् तर्हि पूर्वं किमुक्तं? यत्र प्राधान्येन अल् आश्रीयते तत्रैव स्थानिवद्भाव निषेधः स्यात्, यत्र अप्राधान्येन अलाश्रयणं तत्र निषेधः न स्यात् इति। विधिग्रहण सामर्थ्यात् प्राधान्येन अप्राधान्येन च अलाश्रयणे स्थानिवद्भाव निषेधाय विधिग्रहणं कृतम् इति किल पूर्वमुक्तं। यदि विधिग्रहणं न स्यात् नाम प्राधान्येन अलाश्रयणं तत्रैव स्थानिवद्भाव निषेधः स्यात्, अप्राधान्येन यत्र अलाश्रयणं तत्र स्थानिवद्भाव निषेधः न भवेत्। तर्हि कुत्र दोषः आगच्छति? एकम् उदाहरणं स्वीकुर्मः। प्रपठ्य प्रदीव्य, प्रपठ्य प्रपूर्वक पठधातोः क्त्वा प्रत्ययः, समासानन्तरं क्त्वा प्रत्ययस्य ल्यबादेशः। इदानीं प्रपठ य एवं स्थिते यदि स्थानिवद्भावः तर्हि आर्धधातुकस्येड्वलादेः इति इडागमः प्राप्नोति। इदानीं विधिग्रहणं नास्ति, यत्र प्राधान्येन अलाश्रयणं तत्रैव अयं निषेधः प्रवर्तते। आर्धधातुकस्येड्वलादेः, वलादेः अन्यपदार्थस्य प्राधान्यं, वलादित्वस्य अप्राधान्यं, नाम अप्राधान्येन अलाश्रयणं वर्तते, वल्त्वम् अत्र विशेषणं भवति। तदानीम् अत्र स्थानिवद्भावनिषेधः न स्यात् किल इति शङ्का जायते। तस्य समाधानं प्रत्याख्यानवादी, नाम विधिग्रहणं मास्तु इति यः वदति सः कथयति। कथं कथयति इत्युक्तौ अल्विधौ प्रतिषेधे अविशेषणे अप्राप्तिः तस्य अदर्शनात् इति। बहवः अंशाः वर्तन्ते। तेन किमुक्तम्? अल्विधौ प्रतिषेधे विशेषणे अप्राप्तिः तस्यादर्शनात् इति। प्रथमः अंशः
అల్విధౌ ప్రతిషేధే ఇతి తస్యాదర్శనాత్ తావత్పర్యంతం ప్రథమః అంశః. అల్విధౌ ప్రతిషేధే తస్యాదర్శనాత్ నామ విధిగ్రహణం నాస్తి. యది విధిగ్రహణం నాస్తి తర్హి యత్ర ప్రాధాన్యేన అలాశ్రయణం తత్రైవ అనల్ ఇది నిషేధః ప్రవర్తతే. అప్రాధాన్యేన అలాశ్రయణం తత్ర అనల్ ఇది నిషేధః న ప్రవర్తతే. మాస్తు అనల్ ఇది నిషేధః మాస్తు అసత్యపి ఇది అధ్యాహర్తవ్యం. నామ అప్రాధాన్యేన యత్ర అలాశ్రయణం తత్ర అనల్ ఇది ప్రతిషేధస్య అప్రాప్తావపి ఇది ప్రథమః అంశః. ద్వితీయః అంశః అవిశేషణే ఇతి. విశేషణే ఆర్ధధాతుకస్యేడ్వలాదేః తత్ర వల్ ఇది విశేషణం భవతి. వలాదిత్వం అప్రాధాన్యేన తత్ర ఆశ్రీయతే. వలాదిః ఆర్ధధాతుకం. అతః అవిశేషణే నామ విశేషణే అసత్యపి. విశేషణం ప్రకృతే విశేషణం కిం ఆర్ధధాతుకస్యేడ్వలాదేః ఇత్యత్ర వలాదిత్వం విశేషణం. విశేషణే వలాదిత్వే అసతి వలాదిత్వం అస్తి కిల ఆర్ధధాతుకస్యేడ్వలాదేః ఇత్యుక్తౌ కుత్ర ప్రయోగే ప్రయోగే అసత్యపి కుత్ర ప్రపఠ్య అసత్యపి అనల్ ఇది నిషేధః న ప్రవర్తతే కిల ఇత్యుక్తౌ అప్రాప్తిః అప్రాప్తిః తృతీయః అంశః. కస్య అప్రాప్తిః? కార్యస్య అప్రాప్తిః. విధేః అప్రాప్తిః. ప్రకృతే ప్రపఠ్య ఇత్యత్ర ఆర్ధధాతుకస్యేడ్వలాదేః ఇది ఇడాగమస్య ప్రాప్తిః నాస్తి. కుతః నాస్తి ఇత్యుక్తౌ తస్య అదర్శనాత్. అంతిమః అంశః తస్య అదర్శనాత్. నామ యోయం అంశః వలాదిత్వం ఇడాగమ సంపాదనాయ అపేక్ష్యతే. ప్రకృతే ప్రపఠ్య ఇత్యత్ర ప్రయోగే వలాదిత్వం నాస్తి. వలాదిత్వస్య అదర్శనేన స్వతః ఆర్ధధాతుకస్యేడ్వలాదేః ఇది ఇడాగమస్య ప్రాప్తిః నాస్తి. ఏవంచ ప్రపఠ్య ఏవమేవ ప్రదీవ్య ఇత్యాదౌ ఇడాపత్తిః నాస్తి. అతః విధిగ్రహణం మాస్తు. కస్మిన్ పక్షే? సూత్రారంభ పక్షే. సూత్రమస్తి తథాపి విధిగ్రహణం మాస్తు. స్థానివదాదేశో నల్ ఇది తావన్మాత్రం భవతు ఇది విధిగ్రహణం ప్రత్యాఖ్యాయతే. ప్రదీవ్య ఇత్యాదౌ కథం తత్ర విధిగ్రహణాభావపక్షే దోషః వారితః ఇత్యుక్తౌ ప్రయోగే ప్రదీవ్య ప్రపఠ్య ఇత్యాదౌ వలాదిత్వం నాస్తి. అతః వలాదేః ఆర్ధధాతుకస్య ఇడాగమః ఉచ్యతే. వలాదిత్వస్య అభావేన ఇడాపత్తిః నాస్తి. కుతః ఇడాపత్తిః నాస్తి ఇత్యుక్తౌ వల్త్వం అతిదేष्टुं శక్యతే కిల ఇత్యుక్తౌ కశ్చన విశేషः అత్ర వర్తతే. సామాన్యాతిదేశే విశేషానతిదేశः. యత్ర సామాన్యస్య అతిదేశः భవతి తత్ర విశేషస్య
अतिदेशः न भवति। कुत्र ब्राह्मणवत् क्षत्रियः ब्राह्मणतुल्यः क्षत्रियः। ब्राह्मणतुल्यः क्षत्रियः इत्युक्तौ ब्राह्मणगताः ये सामान्यधर्माः वर्तन्ते ते धर्माः अधिदेष्टुं शक्यन्ते। विशेषधर्माः ये वर्तन्ते ते तत्र नातिदिश्यन्ते। इदं लौकिकम् उदाहरणं। शास्त्रीयम् उदाहरणं भवति समासे अनैपूर्वोक्तो ल्यप् इति। त्वा प्रत्ययस्य ल्यबादेशः विधीयते। क्त्वागत सामान्यधर्मः भवति प्रत्ययत्वम् अथवा क्त्वात्वं प्रत्ययत्वं सामान्यधर्मः। एवञ्च ल्यपि प्रत्ययत्वम् अतिदिश्यते। विशेषस्य वल्त्वस्य अतिदेशः तत्र न भवति। कुतः न भवति? सामान्यातिदेशे विशेषस्य अनतिदेशात्। सर्वत्र इयमेव व्यवस्था वा? न। यत्र यत्नः क्रियते तर्हि तदानीं तत्र सामान्यातिदेशेन साकं विशेषस्यापि अतिदेशः भवति। लोकेपि यदि यत्नः क्रियते तदानीं सामान्यधर्मः एवमेव तत्र विशेषधर्मोऽपि अतिदिश्यते। शास्त्रे यदि विशेषधर्मस्य अतिदेशार्थं कश्चन यत्नः वर्तते चेत् तर्हि विशेषस्यापि अतिदेशः भवति। एकम् उदाहरणं पश्यामः शास्त्रीयं। सनि मीमा घुरभलभ एवम् एतादृशं सूत्रं वर्तते किल। तेन सूत्रेण किं विधीयते? सनिपरे अचः इस् आदेशः विधीयते। मित्सति मा धातुः सन् प्रत्ययः अचः इस् आदेशे सनिमेमा घुरभलभ मा धातुः वर्तते। इस् आदेशे मिस् स सस्यार्थधातुके सकारस्य तकारः मित्सति। तत्र सनिपरे इति वर्तते, परन्तु सस्यार्थधातुके तस्मात् सूत्रात् सि इति पदम् अनुवर्तते। सादौ इति सकारादौ इति नाम तत्र यत्नः कृतः। सन् सकारादिरेव, तथापि तत्र सि सादौ इति पृथक् यत्नः कृतः। यत्र यत्नः क्रियते तत्र विशेषस्यापि अतिदेशः भवति। प्रकृते समासे अनैपूर्वो त्व पूर्वे क्त्वो ल्यप् एतादृशस्थले वा अथवा आर्धधातुकस्येड्वलादेः एतादृशस्थले वा विशेषधर्मस्य विवक्षार्थं प्रयत्नः नास्ति। अतः यत्नाभावेन विशेषधर्मस्य विवक्षा नास्ति। सामान्यातिदेशे विशेषस्य अनतिदेशात् वल्त्वस्य अतिदेशाभावेन विधिग्रहणाभावेपि स्वतः नाम स्थानिवत्व निषेधः अनल् इति मास्तु, तथापि विशेषस्य अतिदेशस्य अभावेन प्रदीव्य इत्यादौ इडापत्तिः नास्ति इति दोषः एवं रीत्या वारितः। एतावता किमुक्तं? विधिग्रहणं मास्तु। सामान्यातिदेशे विशेषस्य अनतिदेशः यत्र यत्नः क्रियते तत्रैव
విశేషస్యాపి అతిదేశః భవతి. అన్యస్య కార్యముచ్యమానం అన్యస్య యథా స్యాత్ నను చైవమర్థం యత్నః క్రియతే. యత్ర అన్యస్య కార్యం అన్యస్య సంపాదనం అపేక్ష్యతే తత్ర యది యత్నః భవతి తాదృశస్థలే ఏవ అయం విశేషధర్మస్య విశేషధర్మః తత్ర అతిదిశ్యతి. నామ సామాన్యాతిదేశः యత్ర యత్ర తత్ర సర్వత్ర విశేషస్య అతిదేశः న భవతి. కిముక్తం బ్రాహ్మణవత్ అస్మిన్ క్షత్రియే వర్తితవ్యం ఇది లౌకికం ఉదాహరణం. బ్రాహ్మణవత్ అస్మిన్ క్షత్రియే వర్తితవ్యం. బ్రాహ్మణగతం యత్ సామాన్యం కార్యం వర్తతే, బ్రాహ్మణः ప్రాతరుత్థాయ స్నానాదికం కరోతి, పూజాదికం కరోతి, తత్సర్వం క్షత్రియే అతిదిశ్యతే. పరంతు బ్రాహ్మణధర్మాः ఏ విశేషాः వర్తంతే పరివేషణాది ధర్మాः తే క్షత్రియే నాతిదిశ్యంతే. అతః తదర్థమేవ విధిగ్రహణం కృతం. భవతా కిముక్తం సామాన్యాతిదేశः, సామాన్యాతిదేశే విశేషస్య అతిదేశः నాస్తి ఇత్యుక్తం. మయా కిముచ్యతే తదర్థమేవ విధిగ్రహణం క్రియతే. విధిగ్రహణస్య తత్రైవ తాత్పర్యం. సామాన్యాతిదేశే విశేషస్యాపి అతిదేశः భవతి. అయమేవ ప్రయత్నः అత్ర. ఏవంచ ప్రకృతే యథా త్వాగత ప్రత్యయత్వస్య అతిదేశः ఏవమేవ విశేషస్యాపి అతిదేశः భవతి. ప్రపఠ్య ఇత్యాదౌ విశేషస్యాపి అతిదేశः భవతి. తద్వారణాయ అనల్ నామ విధిగ్రహణం కృతం. విధిగ్రహణేన సామాన్యాతిదేశే విశేషాతిదేశः తేన సాకం అన్యోపి విశేషः లభ్యతే. యత్ర ప్రాధాన్యేన అలాశ్రయణం తత్ర యథా అల్విధిః అలాశ్రయే విధౌ నిషేధః తథా యత్ర అప్రాధాన్యేన అలాశ్రయణం తత్రాపి అనల్ ఇది నిషేధः ప్రవర్తతే. ఏవంచ విధిగ్రహణస్య వైయర్ధ్యం నాస్తి. విధిగ్రహణేన కిం లభ్యతే? యత్ర ప్రాధాన్యేన అప్రాధాన్యేన వా అలాశ్రయణం ఉభయత్రాపి అనల్ ఇది నిషేధः ప్రవర్తతే ఇతి. ఏవంచ ఏవం రీత్యా విధిగ్రహణస్య సార్థక్యం వర్తతే. ఏతావతా కిముక్తం? సామాన్యాతిదేశే విశేషస్య అతిదేశः నాస్తి. విధిగ్రహణం మాస్తు ఇది విధిగ్రహణం ప్రత్యాఖ్యాతం. విధిగ్రహణేన ప్రాధాన్యేన అప్రాధాన్యేన అలాశ్రయణే స్థానివద్భావ నిషేధः ప్రవర్తతే ఇది అన్యः కథయతి. ఏవం ఉభయోః మధ్యే వాదः ప్రచలతి. ఇదానీం విధిగ్రహణం ప్రత్యాఖ్యాతం ఇది చింతయామः. నామ బ్రాహ్మణవత్ క్షత్రియः నామ బ్రాహ్మణగతాः సామాన్యధర్మాः అతిదిశ్యంతే, విశేషధర్మాः క్షత్రియే నాతిదిశ్యంతే ఇది లోకన్యాయసిద్ధः. ఏవమేవ శాస్త్రేపి సామాన్యస్య అతిదేశः భవతి,
విశేషస్య అతిదేశः న భవతి ప్రదీవ్యా ఇత్యత్ర కిల ఇడాపత్తిః దోషः ఉచ్యతే పరంతు ప్రదీవ్యా ప్రపఠ్య తత్ర ల్యపి ప్రత్యయత్వం అతిదిశ్యతే విశేషధర్మः వలాదిత్వం నాతిదిశ్యతే यदि वलादित्वं नातिदिश्यते कुतः नातिदिश्यते वलादित्वं विशेषधर्मः भवति अतः वलादित्वस्य अतिदेशाभावेन विधिग्रह तत्र इडापत्तिरेव नास्ति विधिग्रहणं मास्तु स्थानिवदादेशो नल् इति विधिग्रहण प्रत्याख्यानवादिनः आशयः तर्हि यद्येवम् अग्रहीत् यट ईटीति सिचः लोपः न प्राप्नोति एतावता किं प्राप्तं विधिग्रहणं प्रत्याख्यातम् कुतः सामान्यातिदेशे विशेषस्य अतिदेशः नास्ति भवतु यदि सामान्यातिदेशे विशेषस्य अतिदेशः न भवति तर्हि अग्रहीत् इत्यत्र यटयीटि इति सिचः लोपः न प्राप्नोति कथं न प्राप्नोति अग्रहीत् ग्रहधातोः लिङ् प्रथमपुरुषैकवचनं तिप्रत्ययः इतश्च इकारलोपः अडागमः अग्रहत् ईडागमः अस्ति सिचो पृक्ते ईडागमः चिलिप्रत्ययः सिजादेशः अनन्तरम् इडागमः ईडागमः अग्रह इस् ईत् एवं वर्तते लुङ् किल अतः लुङि चिलिप्रत्ययः चिले सिज् चिलेः सिजादेशः अग्रह इस् ईत् एवं वर्तते इदानीं यटयीटि इति सूत्रेण सिचः लोपः कर्तव्यः तस्य को वार्थः यटः परस्य सस्य लोपः स्यात् ईटि परे इटः परत्वेन सकारः वर्तते ईट् परत्वेन वर्तते परन्तु ग्रहोलिटि दीर्घः ग्रहः अलिटि दीर्घः इदं सूत्रं यट ईटि इत्यस्य बाधकं भवति अर्थात् परत्वात् पूर्वं किं प्रवर्तते ग्रहोलिटि दीर्घः इति दीर्घः प्रवर्तते अग्रह ईस् ईत् इति इदानीं यट ईटि अनेन सूत्रेण सिज्लोपः कर्तव्यः अग्रह ईस् ईत् इट् कुत्र वर्तते नास्ति यत्त्वम् अतिदेष्टुं शक्यते वा कथं शक्यते सामान्यातिदेशे विशेषस्य अनतिदेशः तर्हि यट ईटि इति सिचः लोपः न प्राप्नोति एवञ्च यदि विशेषस्य अतिदेशः न स्यात् अग्रहीत् इत्यत्र सिचः लोपः न भवेत् कुतः अग्रह इस् ईत् इत्यवस्थायां यटयीटि इति सिज्लोपः प्रवर्तते ग्रहोलिटि दीर्घः इति दीर्घः प्रवर्तते परन्तु यटयीटि इति सिज्लोपस्य असिद्धत्वात् प्रथमतः ग्रहोलिटि दीर्घः इति दीर्घः प्रवर्तते इदानीं विशेषस्य अतिदेशः नास्ति अग्रह ईस् ईत् यदि विशेषस्य यट्वस्य अतिदेशः नास्ति तर्हि यट ईटि
इति सलोपः न भवेत् इति अग्रहीत् इत्यत्र दोषः आगच्छति। भाष्ये किमुक्तं? विशिष्टं हि एषः अनलमाश्रयते इटं नाम इट् इति संपूर्णं रूपं नाम सूत्रोपात्तं रूपमेव अत्र स्थानिवत् सूत्रे आश्रयणीयम् इति अनेन भाष्येनापि लभ्यते। एवञ्च विशेष अनतिदेशे अग्रहीत् इत्यत्र दोषः आगच्छति, तद्वारणाय विधिग्रहणं कर्तव्यं। कृते विधिग्रहणे सामान्यातिदेशेन विशेषस्यापि अतिदेशः भवति, एवञ्च इत्वस्यापि अतिदेशः भवति। अयमेकः विशेषः। अनन्तरम् अनल् विधौ सर्वविभक्त्यन्तः समासः। ततः यत्र प्राधान्येन अलाश्रयणम् अप्राधान्येन अलाश्रयणम् उभयत्रापि स्थानिवद्भाव निषेधः प्रवर्तते। इदमपि एकं प्रयोजनम्। एवञ्च विधिग्रहणम् अवश्यं वक्तव्यम् इति विधिग्रहणस्य अनल् इत्यनेनैव सिद्धौ सत्यां विधिग्रहणेन विशेषातिदेशः तद्वारा प्राधान्येन अप्राधान्येन वा अलाश्रयणे स्थानिवद्भाव निषेधः प्रवर्तते इत्यंशश्च सिद्ध्यति इति सम्पादितम्। एतावता किमुक्तं? विधिग्रहणबलात् सामान्यमपि अतिदिश्यते, विशेषोऽपि अतिदिश्यते इत्युक्तम्। यदि विशेषस्यापि अतिदेशः स्यात् तर्हि दोषः उच्यते। सत्याश्रये विधिरिष्टः, सत्याश्रये इष्टः विधिः न सिद्ध्येत्। इष्टः विधिः न सिद्ध्येत्। आश्रये वलादित्वे तस्य व्याख्यानम्। आश्रीयते इत्याश्रयः, तस्य अर्थः किम्? आश्रीयते इड्विधौ वलादित्वम् आश्रीयते। यत्र वलादित्वम् आश्रीयते नाम वलादित्वनिमित्तकं यत् कार्यं यत्र अपेक्ष्यते, कुत्र अपेक्ष्यते? अरुदिताम् एतादृशस्थले अरुदित, तत्र इष्टं कार्यं न सिद्ध्येत्। अतिव्याप्तिः। कुतः अतिव्याप्तिः इत्युक्तौ इदानीं स्थानिवदादेशः अनल्विधौ इति सम्पूर्णमस्ति। वलादित्वम् आश्रित्य इडागमः कर्तव्यः। ऋदधातोः लङि अरुदितां तस्प्रत्ययः तस्थस्तमिपान्तां तं तामः प्रथमपुरुषद्विवचने तस्प्रत्ययस्य ताम् आदेशः। तामादेशे अरुदितां रुदादिभ्यः सार्वधातुके अनेन सूत्रेण इडागमः कर्तव्यः। रुदादिभ्यः सार्वधातुके, वलादि सार्वधातुके परे तत्र इडागमः कर्तव्यः। अरुद् अरुद् ताम् एवं वर्तते। तत्र अनल्विधौ इति प्रतिषेधः प्राप्नोति। कुतः? वलादित्वम् आश्रित्य इडागमः कर्तव्यः।
यदि वलादित्वम् आश्रित्य इडागमः तर्हि अल्विधिः भवति, अलाश्रयविधिः भवति। तदानीम् अनल्विधौ इति निषेधः प्रवर्तते। तर्हि रुदादिभ्यः सार्वधातुके अनेन सूत्रेण इडागमः न सिद्ध्येत् इति अतिव्याप्तिः तत्र दोषः प्रस्तुतः। भवता किमुक्तम्? अनल्विधौ इति निषेधः प्रवर्तते कुत्र? अरुदिताम् इति स्थले। तत्र किं किम् अपेक्ष्यते? वलादित्वं सार्वधातुकत्वं। वलादित्वं सार्वधातुकत्वम् अपेक्ष्यते। वलादित्वम् अपेक्ष्य इदं कार्यं प्रवर्तते, अतः अल्विधिः भवति, अनल्विधौ इति निषेधः प्रवर्तते इति किल भवता उक्तं। परन्तु तत्तु न युक्तं। कथं तन्मतं प्रत्याख्यातं? स च दोषः कथं वारितः? न वा आनुदेशिकस्य प्रतिषेधात् इतरेण भावः इति। आनुदेशिकस्य प्रतिषेधात् इतरेण भावः इति। आनुदेशिकः अनुदेशः अस्य अस्ति। अनुदेशः नाम प्रयोजनं नाम प्रवर्तकः। आनुदेशिकः नाम अनुदेश शब्दस्य अत्र प्रयोजनम् अर्थः। एवञ्च प्रयुज्यते प्रवृत्त्या निष्पाद्यते इति यदि कर्मणि ल्युट् तदानीं फलमुच्यते। प्रयुज्यते अनेन इति यदि करणे ल्युट् क्रियते तदानीं प्रवर्तकः प्रवर्तवाचकः भवति। इदानीं न वा आनुदेशिकस्य वलादित्वं निमित्तीकृत्य अत्र कार्यं क्रियते, अतः अनल्विधौ इति प्रतिषेधः भवति इति भवता उक्तं। भवतु। अत्र वलादित्व विषये अनल्विधौ इति निषेधः भवतु, परन्तु वलादित्वं स्वतः वर्तते, तस्य अपेक्षा नास्ति। यस्य धर्मस्य अभावे अतिदेशः अपेक्ष्यते स एव धर्मः तत्र अतिदेष्टव्यः। इदानीं सार्वधातुकत्वम् अपेक्ष्यते, अतः सार्वधातुकत्वम् अत्र अतिदेष्टुं शक्यते, तदानीम् अल्विधिः न भवति। अतः अनल्विधौ इति निषेधस्य प्रवृत्तिः अत्र नास्ति। अरुदिताम् इत्यत्र अतिव्याप्तिदोषः नास्ति इति सिद्धान्तिना अयं दोषः परिहृतः। पुनः अतिव्याप्तिः येन प्रदर्शितः सः पुनराक्षिपति। नैतद्व्यवदामहे वलादिः न वलादिरिति। अरुदिताम् इत्यत्र अयं वलादिर्वा वलादिः न वा इत्यत्र अस्माकं विप्रतिपत्तिः नास्ति, वलादिरेव। परन्तु केन सूत्रेण इडागमः कर्तव्यः? रुदादिभ्यः सार्वधातुके। तत्र वलादित्वम् अपेक्ष्यते, सार्वधातुकत्वम् अपेक्ष्यते। वलादेः सार्वधातुके, वलादेः इति सार्वधातुकस्य विशेषणं, वलादेः सार्वधातुकस्य इति। तर्हि वलादित्वम् अपि अपेक्ष्यते किल?
వలాది సార్వధాతుకత్వం అపేక్ష్యతే, సార్వధాతుకత్వం అలాశ్రయ విధి, సార్వధాతుకత్వం అపేక్ష్య కార్యే క్రియమానే అలాశ్రయ విధి మాస్తు నామ, పరంతు వలాది సార్వధాతుకత్వం అతః అయం ప్రౌఢ్యా వదతి స్థానివదాదేశో నల్విధౌ అల్విధిరేవ భవతి, అతః సార్వధాతుకత్వం కథం అతిదేష్టుం శక్యతే, కుతః వలాదేః వలాదిః సార్వధాతుకం ఇతి, వలాది సార్వధాతుకం తత్ర వలాదిత్వం స్వతః సిద్ధం భవతు నామ, పరంతు సార్వధాతుకత్వం ఇతి, పరంతు వలాదిత్వం అపేక్ష్యతే, వలాదిత్వం నాపేక్ష్యతే, పరంతు వలాదిత్వం ఆశ్రిత్య ఇడాగమః ప్రవర్తతే, అతః అలాశ్రయ విధిః భవతి వలాదేః సార్వధాతుకస్య ఇతి, అలాశ్రయ విధిః భవతి. తదనీం అనల్విధౌ ఇతి నిషేధః ప్రవర్తతే ఇతి ప్రౌఢ్యా ఆక్షిపతి, తస్య సమాధానముచ్యతే. నామ అయం ఆక్షేపవాది నైవ ఏవం చింతయతి అలాశ్రయే విధౌ స్థానివద్భావః న భవతి ఇతి. నామ స్థాని సంబంధః అలాహ వర్తతే ఇతి అయం న జానాతి, కేవలం అలాశ్రయే విధౌ అల్ స్థాని వా భవతు ఆదేశో వా భవతు. ఏవం రీత్యా మనసి విచింత్య ఆక్షేపం కరోతి అయం. తదనీం సిద్ధాంతి నామ దోష పరిహర్త పృచ్ఛతి ఆదేశిని అలి ఆశ్రీయమానే ప్రతిషేధో భవతి వా అవిశేషేణ ఆదేశే ఆదేశిని చ. ఆదేశిని ఆదేశీ నామ స్థాని, ఆదేశిని అలి ఆశ్రీయమానే నామ పక్షద్వయం వర్తతే. స్థాన్యలాశ్రయే విధౌ ప్రతిషేధో వా అథవా అవిశేషేణ నామ స్థానీ వా భవతు ఆదేశో వా భవతు. ఏవం రీత్యా విచారः తత్ర ప్రవర్తతే. కుత్ర అరుదితాం ఇత్యత్ర అనల్విధౌ ఇతి నిషేధः ప్రవర్తతే, అతః సార్వధాతుకత్వం అతిదేష్టుం నైవ శక్యతే. తతః రుదాదిభ్యః సార్వధాతుకే ఇతి ఇడాగమః న స్యాత్ ఇతి దోషే ఉక్తే అయం విచారः ప్రవర్తతే. భవాన్ కిం చింతయతి? ఆదేశిని అలి ఆశ్రీయమానే ప్రతిషేధः భవతీతి చింతయతి వా అవిశేషేణ నామ ఆదేశే స్థానిని చ ఉభయత్ర విధౌ స్థానివద్భావ నిషేధः భవతీతి నామ అనల్విధౌ ఇతి నిషేధः భవతీతి భవాన్ చింతయతి వా ఇతి విచారः ప్రవర్తతే. అయం విచారः అగ్రే ప్రచలిష్యతి.